गणेश विद्या गणगौर्युः गायत्री छन्दः गणपतिर्देवता ओम गं गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो प्रचोदयात् एकदन्तं चतुर्वस्तं बालं कुशधारिणं तदञ्जवरदं पुत्राणं अजगत्वयं रक्तं लम्बोदरं जोर्भकर्णकारभ्यवादमं नक्तगन्धायुक्ताङ्गं रक्तपुष्पैर्पूजितं भक्तानां देवं जगत्कारणमच्युतम् आविर्भोजं च इष्टोदो वक्रते व्रजात्मकम् एवं ध्यायन्ति यो नित्यं योगी योगिनां वरः ओं नमः व्रातपतये नमः गणपतये नमः प्रमदपतये नमस्ते सुलम्बोदराय एकदन्ताय विघ्नविनाशने श्रीयवरुदाय श्रीवरदमूर्तये नमो नमः श्रीमन्महागणाधिपतये नमो नमः ओं लं नमस्ते गणपतये त्वमेव प्रत्यक्षं दत्तमसि त्वमेव केवलं कर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं कल्पितं ब्रह्मासि त्वं साक्षादात्मासि नित्यं मृतं वच मे सत्यं वच मे अवतु मां गुट्टुपेट्टुकोंडि अवतु माम् अवतारम् अवश्लोदारम् अवधातारम् अवधातारम् अवानोजानमवशिष्यम् अवस्यात्तात् अवपरस्तात्